तन्मूर्त्या शर्करायितम्। समस्तजननीं वन्दे चैतन्यस्तन्यदायिनीम्। श्रेयसीं श्रीनिवासस्य करुणामिव रूपिणीम्। वन्दे लक्ष्मीपतिं देवं शङ्खचक्रगदाधरम्। विद्यामूर्तिं हयग्रीवं शब्दार्थज्ञानलब्धये। अमृतात्मातमेघावम् अमृताहरणं विभुम्। पाञ्चरात्र अगमाचार्यं वन्दे वैकुण्ठभूपतिम्। विश्वक्सेनं ददातार्क्षं भरद्वाजं कपिञ्जलम्। वसिष्ठादिमुनीन् वन्दे पाञ्चरात्रप्रवर्तकान्। अस्मद्गुरुभ्यो नमः। अस्मत्परमगुरुभ्यो नमः। अस्मत्सर्वगुरुभ्यो नमः। अस्मत्परमेष्टिगुरुभ्यो नमः। गुरुभ्यश्च तद्गुरुभ्यश्च नमो वाकमदीमहे। वृणीमहे च तद्राद्यौ దంపతీ జగదాంపది. అందరూ ఒకసారి స్వామి అమ్మవారికి నమస్కారం చేసుకోండి. ప్రాణాయామ విధానం తెలిసిన వారైతే ప్రాణాయామం చేసి సంకల్ప ముద్రలో కూర్చోండి. లేనివారు అంజలి ఘటించి కూర్చోండి. మాతో పాటు చెప్పగలిగితే, పలకగలిగితే పలకండి. లేదంటే మధ్యలో ధ్యానం చేసుకుంటా ఉండండి మనసులో. శుక్లాంబరధరం విష్ణుం శశివర్ణం చతుర్భుజం ప్రసన్నవదనం ధ్యాయేత్ సర్వవిఘ్నోపశాంతయే. యస్య ద్విరదవక్త్రాద్యాః పారిషద్యా పరశతం విఘ్నం నిఘ్నంతి సతతం విష్వక్సేనం తమ ఆశ్రయే. గోవింద గోవింద గోవింద. అస్య శ్రీ భగవతో మహాపురుషస్య విష్ణోరాజ్ఞయా ప్రవర్తమానస్య అద్య బ్రహ్మణः ద్వితీయ శ్రీ శ్వేతవరాహకల్పే వైవస్వతమన్వంతరే అష్టావింశతమే కలియుగే ప్రథమపాదే జంబూద్వీపే భారతవర్షే భరతఖండే శకాబ్దే మేరోः దక్షిణదిగ్భాగే కృష్ణాకావేర్యోర్మధ్యదేశే ఆదివరాహక్షేత్రే సువర్ణముఖరీ ఉత్తరదిగ్భాగే పద్మసరోవరీ తీర్థసమీపే శుకపర్యాగ్రహారే అస్మిన్ వర్తమానే వ్యవహారికచాంధ్రమానేన ప్రభవాది షష్ఠి విజయాభ్యుదయ నామ సంవత్సరానామధ్యే మంగళకర క్రోధినామ సంవత్సరే ఉత్తరాయణే శశిర ఋతौ మాఘమాసే కృష్ణపక్షే చవిత్యాం శుభరితౌ వాసరः స్థిరవాసరయుక్తాయాం ఉత్తరానక్షత్రయుక్తాయాం శ్రీ విష్ణుయోగ శ్రీ విష్ణుకరణ శుభయోగ శుభకరణ ఏవం గుణ విశేషణ విశిష్టాయామస్యాం శుభదిథౌ అస్య యజమానస్య గోత్రోద్భవస్య. అందరూ మీ యొక్క గోత్రము, మీ పెద్దవాళ్ళ పేర్లు, మీ పేరు, మీ భార్య పిల్లల పేర్లు అన్నీ కూడా ఒకసారి స్మరించుకోండి, సంకల్పం చేసుకోండి. எல்லாரும் உங்க பேரு, கோத்திரம் எல்லாமே சங்கல்பம் பண்ணிக்கோங்க. உங்க ஆத்துல இருக்கிறவா பேரு எல்லாமே ஒரு வாட்டி சங்கல்பம் பண்ணிக்கோங்க. सब लोग आपका गोत्र नाम स्मरण कीजिए, संकल्प कीजिए. చెప్పండి అందరూ. మమ క్షేమస్థైర్య ధైర్య వీర్య విజయ అభయ ఆయు ఆరోగ్య ఐశ్వర్య అభివృద్ధ్యర్థం ధర్మ అర్థ కామ మోక్ష చతుర్విధ ఫల పురుష అర్థ సిద్ధ్యర్థం ధన కనక వస్తు వాహన అభివృద్ధ్యర్థం మహాలక్ష్మ్యాः పరిపూర్ణ కృపా కటాక్ష సిద్ధ్యర్థం. మీరు ఏ కోరికతో అయితే అమ్మవారికి లేదా సంకల్పంతో లేదా మొక్కుబడిగా కానీ ఈ యొక్క కళ్యాణోత్సవాన్ని నిర్వర్తిస్తున్నారో ఆ యొక్క కోరికను ఒకసారి స్వామి అమ్మవారికి విజ్ఞాపనం చేసుకోండి. எதனால நீங்க இந்த கைங்கரியத்தை பண்றீங்களோ அந்த சங்கல்பத்தை ஒரு வாட்டி தாயாருக்கு விஜ்ஞாபனம் பண்ணுங்க. जिस कामना के लिए आप। ये कल्याणोत्सव कर रही है, उस कामना को एक बार माताजी को विज्ञापन कीजिए। చెప్పండి। మమ మనోభీష్ట ఫల సిద్ధ్యర్థం శ్రీ అలర్మేల్ మంగా సమేత శ్రీనివాస స్వామినః నిత్య కళ్యాణ మహోత్సవం ఆచార్య అనేన సహాయేన కారయిష్యే। అందరూ ఒకసారి స్వామి అమ్మవారికి నమస్కారం చేసుకోండి। అలమేలుమంగ వరద గోవింద గోవింద। పద్మప్రియే పద్మిని పద్మహస్తే పద్మాలయే పద్మదళాయతాక్షి విశ్వప్రియే విష్ణుమనోనుకూలే త్వత్పాదపద్మం మయి సన్నిధత్స్వ। ನಮಃ ಪದ್ಮಾವತಿ। ಪದ್ಮಾವತಿ ಅಮ್ಮನವರ ಕಲ್ಯಾಣೋತ್ಸವ ಕಾರ್ಯಕ್ರಮ ತಿರುಚಾನೂರಿನಿಂದ ಪ್ರತ್ಯಕ್ಷ ಪ್ರಸಾರವನ್ನು ನಾವೆಲ್ಲರೂ ವೀಕ್ಷಿಸ್ತಾ ಇದ್ದೇವೆ. ಆತ್ಮೀಯ ವೀಕ್ಷಕರೇ, ಪುಣ್ಯಪ್ರದವಾದಂತಹ ಈ ಕಾರ್ಯಕ್ರಮದಲ್ಲಿ ಅರ್ಚಕವರೇಣ್ಯರು ದೇಶದ ನಾನಾ ಮೂಲೆಗಳಿಂದ ಬಂದ ಭಕ್ತರನ್ನು ತಾಯಿಯ ಸ್ವಾಮಿಯ ಸನ್ನಿಧಾನದಲ್ಲಿ ಕುಳ್ಳಿರಿಸಿ ಅವರಿಂದ ಸಂಕಲ್ಪವನ್ನು ಮಾಡಿಸಿ ಇನ್ನು ಈ ಕಾರ್ಯಕ್ರಮ ಪರಿಪೂರ್ಣವಾಗುವವರೆಗೂ ಕೂಡ ಲೌಕಿಕ ವಿಚಾರಗಳನ್ನೆಲ್ಲವನ್ನು ಕೂಡ ವಿಸ್ಮರಿಸಿ ತಾಯಿಯ ಹಾಗೂ ಭಗವಂತನ ನಾಮಸ್ಮರಣೆಯಲ್ಲಿ ಇರುವಂತೆ ಎಲ್ಲ ಭಕ್ತರಿಗೂ ಕೂಡ ವಿಶೇಷವಾಗಿ ಉಪದೇಶವನ್ನು ಮಾಡಿ ಕಲ್ಯಾಣೋತ್ಸವ ಕಾರ್ಯಕ್ರಮವನ್ನು ಆರಂಭಿಸ್ತಾ ಇದ್ದಾರೆ. ಪಾಂಚರಾತ್ರ ಆಗಮೋಕ್ತ ಪ್ರಕಾರವಾಗಿ ಪದ್ಮಾವತಿ ಅಮ್ಮನವರಿಗೂ ಶ್ರೀನಿವಾಸ ದೇವರಿಗೂ ಕೂಡ ಕಲ್ಯಾಣೋತ್ಸವವನ್ನು ನೆರವೇರಿಸಿಕೊಡುವಂತಹದ್ದು. ಇಂತಹ ಕಲ್ಯಾಣೋತ್ಸವ ಕಾರ್ಯಕ್ರಮ ಶುದ್ಧಿ ಪುಣ್ಯಾಹ ವಾಚನ ಕಾರ್ಯಕ್ರಮದಿಂದ ಆರಂಭವಾಗ್ತಾ ಇದೆ. ನಿರ್ವಿಘ್ನ ಪರಿಸಮಾಪ್ತಿಗಾಗಿ ವಿನಾಯಕನ ಪೂಜೆಯ ಪರ್ಯಾಯವಾಗಿ ವಿಶ್ವಕ್ಸೇನ ಆರಾಧನೆಯನ್ನು ಮಾಡುತ್ತಾ ಈ ಸ್ಥಳಶುದ್ಧಿ, ವಾತಾವರಣ ಶುದ್ಧಿ, ದ್ರವ್ಯಶುದ್ಧಿ, ಆತ್ಮಶುದ್ಧಿಗಾಗಿ ನಡೆಸುವಂತಹ ಶುದ್ಧಿ ಪುಣ್ಯಾಹ ವಾಚನ ಕಾರ್ಯಕ್ರಮ ಆರಂಭವಾಗ್ತಾ ಇರುವಂತಹದ್ದು. ಇಂತಹ ಶುದ್ಧಿ ಪುಣ್ಯಾಹ ವಾಚನೆಯ ನಂತರ ಶ್ರೀನಿವಾಸ ದೇವರ ಬಲಗೈಗೆ ಕಂಕಣ ಧಾರಣೆ ಇರುತ್ತದೆ. ಹಾಗೆ ಪದ್ಮಾವತಿ ಅಮ್ಮನವರ ಎಡಗೈಗೂ ಕೂಡ ಕಂಕಣವನ್ನು ಕಟ್ಟುತ್ತಾರೆ. ಶ್ರೀನಿವಾಸ ದೇವರಿಗೆ ಯಜ್ಞೋಪವೀತವನ್ನು ಸಮರ್ಪಣೆ ಮಾಡ್ತಾರೆ ಬಹಳ ಭಕ್ತಿಯಿಂದ, ಶ್ರದ್ಧೆಯಿಂದ. ನಂತರ ಕನ್ಯಾದಾನ ಅನ್ನುವಂತಹ ಕೈಂಕರ್ಯವಿರುತ್ತದೆ. ತಾಯಿಗೂ ಭಗವಂತನಿಗೂ ಸೇರುವಂತೆ ಉದ್ದವಾದಂತಹ ಪುಷ್ಪಮಾಲೆಯನ್ನು ಸಮರ್ಪಣೆ ಮಾಡಿ ಮಧ್ಯದಲ್ಲಿ ಹರಿವಾಣ, ಅದರ ಮೇಲೆ ತೆಂಗಿನಕಾಯಿ, ಆ ತೆಂಗಿನಕಾಯಿಯ ಮೇಲೆ ಆ ಹಾರ ಬರುವಂತೆ ಮಾಡಿ ಕೈಯಲ್ಲಿ ಮಂತ್ರಾಕ್ಷತೆ ಹಿಡಿದು ಮಂತ್ರಗಳನ್ನು ಉಚ್ಚರಿಸುತ್ತಾ ಆ ಕಟ್ಟ ಕಡೆಯಲ್ಲಿ ಆ ತೆಂಗಿನಕಾಯಿಯ ಮೇಲೆ, ಹಾರದ ಮೇಲೆ, ಮಂತ್ರಾಕ್ಷತೆಯ ಮೇಲೆ ಕ್ಷೀರವನ್ನು ಸಮರ್ಪಿಸುತ್ತಾ ಅಭಿಷೇಕವನ್ನು ಆಚರಿಸಿ ಆ ಮಂತ್ರಾಕ್ಷತೆಯನ್ನು ತಾಯಿಗೂ ಭಗವಂತನಿಗೂ ಅರ್ಪಿಸಿ ಪುಷ್ಪಮಾಲೆಯನ್ನು ತಾಯಿಯ ಸಿಂಹಾಸನದಲ್ಲಿರಿಸಿ 33 ಕೋಟಿ ದೇವತೆಗಳ ಪ್ರತಿನಿಧಿಯಾಗಿ ಅಗ್ನಿಕುಂಡದಲ್ಲಿ ಅಗ್ನಿದೇವರ ಪ್ರತಿಷ್ಠೆಯನ್ನು ಮಾಡುವಂತಹದ್ದು. ಅಗ್ನಿ ಪ್ರತಿಷ್ಠೆಯ ನಂತರ ಮಂಗಳಕರವಾದಂತಹ ಕಲ್ಯಾಣೋತ್ಸವದಲ್ಲಿ ಮಾಂಗಲ್ಯದ ಪೂಜೆಯನ್ನು ಮಾಡಿ ಸ್ವಾಮಿಯ ಕೈಯನ್ನು ಮುಟ್ಟಿಸಿ ಪದ್ಮಾವತಿ ಅಮ್ಮನವರ ಕುರುಳಿಗೆ ಮಾಂಗಲ್ಯದ ಧಾರಣೆ, ಕರ್ಪೂರ ನೀರಾಜನದ ಸಮರ್ಪಣೆ, ಮಾಲಾ ಪರಿವರ್ತನೆ, ಅಕ್ಷತಾರೋಪಣೆ ಎಲ್ಲ ಕೈಂಕರ್ಯಗಳನ್ನು ನೆರವೇರಿಸಿಕೊಡುತ್ತಾರೆ ಅರ್ಚಕ ವರೇಣ್ಯರು. ಪಾಂಚರಾತ್ರ ಆಗಮೋಕ್ತ ಪ್ರಕಾರವಾಗಿ ಸಕಲ ವೇದಗಳ ಆಗಮಗಳ ಅಭಿಮಾನಿನಿಯಾಗಿರುವಂತಹ ತಾಯಿ ಪದ್ಮಾವತಿ ಅಮ್ಮನವರು ತಮ್ಮ ಈ ಕಲ್ಯಾಣೋತ್ಸವ ಕಾರ್ಯಕ್ರಮ ಸಂದರ್ಭದಲ್ಲಿ ಲೋಕ ಕಲ್ಯಾಣಾರ್ಥವಾಗಿ ಸ್ವಾಮಿಯ ಮಾರ್ಗವನ್ನೇ ಅನುಸರಿಸುತ್ತಾ ವೇದ ಪಂಡಿತರಿಂದ ವೇದ ಪಾರಾಯಣ ಪ್ರಿಯನಾದಂತಹ ಆ ಶ್ರೀ ಮಹಾವಿಷ್ಣುವಿನ, ಶ್ರೀಮನ್ನಾರಾಯಣನ, ಶ್ರೀ ಶ್ರೀನಿವಾಸನ ಸ್ತುತಿರೂಪವಾಗಿರತಕ್ಕಂತಹ ಮಹಿಮೆಯನ್ನು ತಿಳಿಸುವಂತಹ ವೇದ ಪಾರಾಯಣವನ್ನು ಮಾಡಿಸುವಂತಹದ್ದು, ಅದನ್ನು ಕೇಳುವ ಭಾಗ್ಯವನ್ನು ಭಕ್ತರಾದ ನಮ್ಮೆಲ್ಲರಿಗೆ ಕಲ್ಪಿಸಿಕೊಡ್ತಾ ಇರುವಂತಹದ್ದು. ನಾವು ಕೂಡ ಆ ವೇದ ಮಂತ್ರಗಳನ್ನು ಕೇಳುತ್ತಾ ಪದ್ಮಾವತಿ ಅಮ್ಮನವರ ಈ ಕಲ್ಯಾಣೋತ್ಸವ ಕಾರ್ಯಕ್ರಮದಲ್ಲಿ ನೇರ ಪ್ರಸಾರದಲ್ಲಿ ಪಾಲ್ಗೊಂಡು ತಾಯಿಯ ಮತ್ತು ಭಗವಂತನ ಪರಮಾನುಗ್ರಹಕ್ಕೆ ಪಾತ್ರರಾಗೋಣ. ಇವರೀರ್ವರನ್ನು ಕೂಡ ನಮ್ಮ ಹೃದಯ ಮಂದಿರದಲ್ಲಿ ಇರಿಸಿಕೊಂಡು ಸರ್ವದಾ ನಾಮಸ್ಮರಣೆಯನ್ನು ಮಾಡುತ್ತಾ ನಮ್ಮ ಯಾವುದೇ ಕಷ್ಟ ಇದ್ದರೂ ಕೂಡ ಅದನ್ನು ಅವರಲ್ಲಿ ಸಮರ್ಪಿಸುತ್ತಾ ಅದನ್ನು ಕಷ್ಟದಿಂದ ನಮ್ಮನ್ನು ದೂರ ಮಾಡಿ ನಮ್ಮನ್ನು ಉದ್ಧರಿಸು, ಜ್ಞಾನಭಕ್ತಿ ವೈರಾಗ್ಯವನ್ನು ನೀಡಿ ನಮ್ಮನ್ನು ದಯಪಾಲಿಸು ಎಂಬುದಾಗಿ ಪ್ರಾರ್ಥನೆಯನ್ನು ಸಲ್ಲಿಸುತ್ತಾ ನಮ್ಮ ಈ ಮಾನವ ಜನ್ಮದ ಸಾರ್ಥಕತೆಯನ್ನು ಪಡೆದುಕೊಳ್ಳೋಣ. ಪದ್ಮಾವತಿ ಅಮ್ಮನವರು ಶುಕಪುರಿ ಅಗ್ರಹಾರದಲ್ಲಿ ಭಕ್ತರ ಅಭೀಷ್ಟಗಳನ್ನು ಪೂರೈಸುತ್ತಾ ಪ್ರತಿನಿತ್ಯವೂ ಕೂಡ ಅನೇಕ ಉತ್ಸವಗಳನ್ನು ಭಕ್ತರಿಂದ ಪಡೆದುಕೊಳ್ತಾರೆ. ಶುಕಪುರಿ ಅಗ್ರಹಾರ ಅಂತ ಹೇಳ್ತಾರೆ, ಕಲ್ಯಾಣಪುರ ಎಂಬುದಾಗಿಯೂ ಕೂಡ ಹೇಳ್ತಾರೆ. ಕಲ್ಯಾಣಪುರ ವಾಸಿನಿ ಎಂಬುದಾಗಿ ಕಾರುಣ್ಯ ಕಲ್ಪಲತಿಕೆ ಪದ್ಮಾವತಿ ನಮೋಸ್ತುತೆ. ಅಂತಹ ಆ ಪದ್ಮಾವತಿ ಅಮ್ಮನವರು ತಮ್ಮ ಕಡೆಗಣ್ಣಿನ ನೋಟದಿಂದಲೇ ಪ್ರಪಂಚದ ಸೃಷ್ಟಿ, ಸ್ಥಿತಿ, ಲಯ, ನಿಯಮನ, ಜ್ಞಾನ, ಅಜ್ಞಾನ, ಬಂಧ, ಮೋಕ್ಷ ಇವುಗಳನ್ನೆಲ್ಲವನ್ನು ಕೂಡ ಉಂಟು ಮಾಡಿಕೊಡ್ತಕ್ಕಂಥವರು. ಯಂ ಕಾಮಯೇ ತಂ ತಂ ಉಗ್ರಂ ಕೃಣೋಮಿ ತಂ ಬ್ರಹ್ಮಾಣಂ ತಂ ಋಷಿಂ ತಂ ಸುಮೇಧಾಂ. ಯಾರನ್ನು ಯಾವ ಪದವಿಯಲ್ಲಿ ಆದರೂ ಕೂಡ ಕುಳ್ಳಿರಿಸಬಲ್ಲೆ, ಯಾರಿಗೆ ಏನನ್ನಾದರೂ ಕೂಡ ನಾನು ನೀಡಬಲ್ಲೆ ಅನ್ನತಕ್ಕಂತಹದ್ದು ಆ ಭಗವಂತನ ಅನುಗ್ರಹದಿಂದ ತಾಯಿ ಎಲ್ಲವನ್ನು ಕೂಡ ಉಂಟು ಮಾಡ್ತಾ ಇದ್ದಾಳಂತೆ. ಅಂತಹ ಆ ತಾಯಿಯ ಉತ್ಸವದಲ್ಲಿ ಪಾಲ್ಗೊಳ್ಳುವ ಭಾಗ್ಯವನ್ನು ನಮ್ಮೆಲ್ಲರಿಗೆ ಕಲ್ಪಿಸಿಕೊಟ್ಟು ನಮ್ಮನ್ನು ಉದ್ಧರಿಸ್ತಾ ಇದ್ದಾನೆ ಸ್ವಾಮಿ ಶ್ರೀ ಶ್ರೀನಿವಾಸ ಹಾಗೂ ಪದ್ಮಾವತಿಯಮ್ಮನವರು. ಇಂತಹ ಈ ಸಮಯವನ್ನು ನಾವೆಲ್ಲರೂ ಕೂಡ ಸದುಪಯೋಗಪಡಿಸಿಕೊಂಡು ನಮ್ಮ ಬಂಧುಗಳನ್ನು, ಬಾಂಧವರನ್ನು, ಮಿತ್ರರನ್ನು ಈ ಕಾರ್ಯಕ್ರಮದಲ್ಲಿ ಭಾಗಿಗಳಾಗುವಂತೆ ಪ್ರೇರೇಪಿಸಿ ಕೃತಕೃತ್ಯರಾಗೋಣ. ನಮಃ ಪದ್ಮಾವತಿ. ವೇದ ಪವಿತ್ರವತೆ ಪವಿತ್ರೇಣ ಪುನಾಹಿಮಾ ದೇವದೀದ್ಯತೆ ಅಗ್ನೇ ಕೃತ್ವಾ ಕೃತೋಗಂ ವೃಣು ಯತ್ತೆ ಪವಿತ್ರಮರ್ಚಿಷಿ ಅಗ್ನೇ ವಿಡತಮಂತರಾ ತೇನ ಪುನೀಮಹೇ ಭಾಭ್ಯಾಂ ದೇವ ಸವಿತಃ ಪವಿತ್ರೇಣ ಸವೇನ ಚ ಇದಂ ಬ್ರಹ್ಮ ಪುನೀಮಹೇ ವೈಶ್ವದೇವಿ ಪುನತಿ ದೇವ್ಯಾಗಾತ್ ಯಸ್ಯೈ ಬಹ್ವೇಸ್ತನುವೋ वीतपृष्ठाः ಮದಂತಃ ಸಧಮಾದ್ಯೇಷು वयङ्कस्याम पतयोरगीणां वैश्वानरो रश्मिभिर्मा पुनातो पादः प्राणेन शिरोमयो भूः पृथिवी पयसापयोभिः शतावरी यज्ञये मा पुनीता बृहद्भिः सविदस्रभिः परिषट्ठैर्देवमन्वभिः अग्ने दक्षैः पुनाहिमा तेन देवा अपुनता तेनापो दिव्यङ्गशः तेन दिव्येन ब्रह्मणा इदं ब्रह्म पुनीमहे पावमानीरध्येति ऋषिभिः संहृतकं रसं सर्वगुंसपूतमस्नाति सदितं मातरिश्वना पावमानीर्यो अध्येति ऋषिभिः संहृतकं रसं तस्मै सरस्वती दुहे क्षीरकं सर्पिर्मधोदक पावमाने स्वस्तिगणीः सुदुघाहि पयस्वतीः ऋषिभिः सम्भृतो रसः ब्राह्मणे स्वमृतकं हितं पावमानेत्सन्तु नः लोकमथ अमां कामान् समर्थयन्तु नः देवैर्देवैः समाभृताः पावमाने स्वस्तिगणीः सुदुघाहि घृतश्च्युतः ऋषिभिः सम्भृतो रसः ब्राह्मणे स्वमृतकं हितं तेन देवा पवित्रेण आत्मानं पुनते सदा तेन सहस्रधारेण पावमान्यः पुनन्तु मां प्राजापत्यं पवित्रम् सदाद्यामकं हिरण्मयं तेन ब्रह्मविदो वयम् ओदं ब्रह्म पुनीमहे इन्द्रः सुनीति सह मा पुनातु सोमस्वस्या वरुणः समीच्या यमो राजा अप्रमृणाभिः पुनातु मा जातवेदामोर्जयन्त्या पुनादो भूर्भुवः सुवः तत्संयोरावृणीमहे गातुं यज्ञाय गातुं यज्ञपतये दैवीः स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः ऊर्ध्वं जिगातु भेटज शन्नो अस्तु द्विपदे सञ्चतुष्पदे ॐ शान्तिः शान्तिः शान्तिः। ॐ तेषाम् असुराणां तिस्रः पुरः आसन् अयस्मै अवमा अथ रजता अथ हरिणीताः देवाः जेतुं नाशक्नुवन् ताः उपसदेत्युपासदा एव अजिगीषन् तस्मात्। आहुः च एवं वेदायः च न उपसदेत्युपसदा वै महापुरमिति महापुरं जयन्ति इति ते इषं समिति अकुर्वताग्निम् अनेकं सोमं शल्यं विष्णुं तेजनं ते अब्रुवन्नेकः इमाम् अशिष्यति इति रुद्रः इति अब्रुवन्ने रुद्रः वै क्रूरः सः अस्य तु इति सः ब्रवीते वरं वृणये अहम् एव पशूनाम् अधिपतिरित्यधिपतिः असानि इति तस्माः ते रुद्रः पशूनाम् अधिपतिरित्यधिपतिः तां रुद्रः अवेति असृजते सः तिस्रः पुरः भित्त्वा येभ्यः लोकेभ्यः असुरान् प्रेति अनुगता यत् उपसद इत्युपासदः उपसत्यन्त इत्युप सत्यन्ते भ्रातृव्यपरानुत्या इति भ्रातृव्यपरानुत्यये नान्याम् आहुतिमित्याहुतिं पुरस्तादे जुहुयाते यत् अन्याम् आहुतिमित्याहुतिं पुरस्तादे जुहुयात् अन्यत् मुखं कुर्यात् श्रुवेण आघारमित्याघारं घारं येति घारयति यज्ञस्य प्रज्ञात्या इति प्राज्ञात्यै पराङ् अतिक्रम्येत्यतिक्रम्य जुहोति पराजः एवा एभ्यः लोकेभ्यः यजमानः भ्रातृव्यान् प्रेति नुदते पुनः अत्याक्रम्येत्यति आक्रम्य उपलतमित्युपलतम् जुहोति प्रणुद्येति प्राणुद्य एव येभ्यः लोकेभ्यः भ्रातृव्यान् जित्वा भ्रातृव्यलोकमिति भ्रातृव्यलोकम् अभ्यारोहतीत्यभि आरोहति देवाः वैयाः प्रातः उपसद इत्युपसदः उपासीदन्नित्युप असीदन् अह्नः ताभिः असुरान् प्रेति अनुदन्तायाः सायं रात्र्यै ताभिः यत् सायं प्रातरिति सायं प्रातः उपसद इत्युपासदः उपसत्यन्त इत्युपासत्यन्ते अहोरात्राभ्यामित्यः रात्राभ्याम् एव तदेजमानः भ्रातृयाने प्रेति नुदते याः प्रातः याज्याः स्युः ताः सायं वाक्या इति पुनः वाक्याः कुर्यात् अयादयामध्वायेत्ययादयामाध्वाय तिस्रः उपसद इत्युपासदः उपेति एति त्रयः इमे लोकाः इमान् एव लोकान् प्रीणाति षट् समिति बध्यन्ते षट् वै ऋतवः ऋतून् एव क्रीणाति द्वादशाहीने सोमे उपेति एति द्वादशामासाः संवत्सर इति संवत्सरः संवत्सरमिति संवत्सरम् एव प्रीणाति चतुर्विंशतिरिति चतुर्विंशतिः समिति पद्यन्ते चतुर्विंशतिरिति चतुर्विंशतिः अर्धमासा इत्यर्थमासाः अर्धमासानित्यर्थमासान् एव प्रीणाति आराग्रामित्याराग्राम् अवान्तरदीक्षामित्यवान्तरा दीक्षाम् उपेति याते यः कामयेता अस्मिन् मे लोके अर्धकां स्यात् इति एकम् अग्रे अथ द्वौ अथ त्रीन् अथ चतुरः एषा वै आराग्रेत्यारा अग्राः अवान्तरदीक्षा इत्यवान्तर दीक्षा अस्मिन् एव अस्मै लोके अर्धकं भवति परोवरीयसीमिति परः अवान्तरदीक्षामित्यवान्तरा दीक्षाम् उपेति यात् याः कामयेता अमुष्मिन् मे लोके अर्धकं। स्यात् इति चतुरः अग्रे अथ त्रीन् अथ द्वौ अथ एकम् एषा वै परोवरीयसीति परः वरीयसी अवान्तरदीक्षेत्यवान्तरदीक्षा अमुष्मिन् एव अस्मै लोके अर्धकं भवति स्वर्गमिति स्वागं वै एते लोकं यन्ति ये उपसदैत्युपासतः उपयन्तीत्युपायन्ति तेषां यः नयत इत्युतो नयते हीयते एव सः न पुजति अनेषि इति सोन्नियमिति सोन्नियमः इवायः वै स्वार्थे रामिति स्वार्था इदां यदां श्रान्तः हीयते उत सः नित्याय सः वसति तस्मात् सकृते उन्नीयेत्युत नीयना अपरम् उदिति नयेतादध्या उदिति नयेता एतदेव वै पशूनां रूपं रूपेण एव पशून् अवेति रुन्धे यज्ञा देवेभ्यः निलागता विष्णोः रूपं कृत्वा सः पृथिवीं प्रेते अभिजते तां देवाः स्थाने सखं रभ्येति रभ्या ऐच्छन्नेताम् इन्द्रः उपर्युपरीत्युपरि उपरि अदिति अक्रामते सः अब्रवीते कः माः अयम् उपर्युपरीत्युपरि उपरि अदिति अक्रमीति इति अहम् दुर्गैर्विदुहोगे हन्ता इति अथ कः त्वम् इति अहं दुर्गादिति दुहोगात् माहर्तेत्याहर्ता इति सः अब्रवीत् दुर्गैति दुहोगे वै हन्ता अवोचसाः अयं वाममोष इति वाममोषः सप्तानां गिरीणां परस्ताः देवित्तं वेद्यम् असुराणां विभर्तितां जहीयति दुर्गैति दुर्गे हन्ता असि इति सः दर्भपुञ्जीलमिति दर्भा कुञ्जीलं भद्रकेत्युदुर्ख्या सप्तगिरीन् भित्त्वा ताम् अहन् सा अब्रवीत् दुर्गादिति दुहोगात् वै आहर्तेत्याहर्ताः अवोचसाः एतं येति हरा इति तं येभ्यः यज्ञः एव यज्ञं येति अभरत् यते तते वित्तं वेद्यम् असुराणाम् अविन्दन्ता तत् एकं वेद्यैः वेदित्वमिति वेदित्वम् असुराणां वै इयम् अग्रे आसीत् यावत् आसीनः परापश्यतीति परापश्यति तावत् देवानां ते देवाः अब्रुवन् अस्तु एव नः अस्याम् अपीति इति क्रियते वः दास्यामः इति यावत् इयं सदावृकीत्रिः परिक्रामतीति परिक्रामति तावत् नः दत्ता इति सः इन्द्रः सदावृकीरूपं कृत्वा इमां त्रिः सर्वदा परीति अक्रामत् तत् इमाम् अविन्दन्त यत् इमाम् अविन्दन्त तत् वेद्यै वेदित्वमिति वेदित्वं सा वै इयं सर्वा एव वेदिः यदि रक्ष्यामि इति तो वै अवमायेत्यव मायागजन्ते त्रिगुंशते पदानि पश्चात् तिरस्त्री भवति षट्त्रिगुंशतिः षट् प्राची चतुर्विंशतिरिति चतुर्विंशतिः पुरस्तात् तिरस्त्री दश दशेति दश दशासमिति पद्यन्ते दशाक्षरेति दश अक्षरा विराडिति विराट् अन्नं विराडिति विराट् विराजेति विराजा एव अन्नाद्यमित्यन्नाद्यम् अवेरुन्धे उदिति हन्ति यत् एव अस्याः अमेध्यम् तद् अपेति हन्ति उदिति हन्ति तस्मात् ओषधयः परेति भवन्ति बर्हिः शृणाति तस्मात् ओषधयः पुनः एति भवन्ति उत्तरमित्युत्तरम्। बर्हिषः उत्तरबर्हिरित्युत्तरा बर्हिः शृणाति प्रजा इति प्राजाः वै बर्हिः यजमानः उत्तरबर्हिरित्युत्तरा यजमान एव अयजमानात् उत्तरमित्युत्तरं करोति तस्मात् यजमानः अयजमानात् उत्तर इत्युत्तरः यत् वै अनीशानः भारम् आदत्त इत्यादत्ते विधि वै सः लिशते यत् द्वादशान्नस्येति सा अन्नस्य उपसद इत्युपासदः स्युः तिस्रः अहीनस्य यज्ञस्य विलोमेति विलोमा क्रियेत तिस्रः एव साह्नस्येति सा अन्नस्य उपसद उपसद इत्युपासदः द्वादश अहीनस्य यज्ञस्य सवीर्यत्वायेति यत्त्वायेति सवीर्या त्वाय अथो इति सलोमेति सा लोमा क्रियते क्रियते वत्सस्य एकः स्तनः भागीः सः अथ एकं स्तनं व्रत उपेति एति अथ द्वौ अथ त्रीन् अथ चतुरः एतत् वै क्षुरभवेति क्षुरभवे नाम व्रतं येन प्रेति जातानि भ्रातृयान् नुदते प्रतीति जनिष्यमानान् अथो इति कनिकसा एव भूयः उपेति एति चतुरः अग्रे स्तनान् व्रतम् उपेति एति अथ त्रीन् अथ द्वौ अथ एकम् एतत् वै सुजघनमिति सुजघनं नाम व्रतं तपस्यं स्वर्ग्यमिति सुवाह्यम् अथो इति प्रेति एव जायते प्रजयेति राजया पशुभिरिति पशुभिः यवागोः राजन्यस्य व्रतं क्रूरा इव वै यवागोः क्रूरः इव राजन्यः वज्रस्य रूपं समृद्ध्या इति समृद्धिः आमिक्षा वैश्यस्य पाकयज्ञस्येति पाकयज्ञस्य रूपं पुष्यै पयः ब्राह्मणस्य तेजः वै ब्राह्मणः तेजः पयः तेजसा एव तेजः पयः आत्मन् धत्ते अथ इति पयसा वै गर्भाः वर्धन्ते गर्भा इव खलु वै एषः यत् दीक्षितः यत् अस्य पयः व्रतं भवति आत्मानम् एव तत् वर्धयति त्रिव्रत इति त्रिव्रतः वै मनोः आसीत् द्विव्रता इति द्विव्रताः असुराः एकव्रता इत्येकव्रताः देवाः प्रातः मध्यन्दिने सायं तत् मनोः व्रतम् आसीत् पाकयज्ञस्येति पाकयज्ञस्य रूपं पुष्यै प्रातः च सायं च असुराणां निर्मध्यमिति निः मध्यम् क्षुधः रूपं ततः ते परेति अभवन् मध्यन्दिने मध्यरात्र इति मध्यरात्रे देवानां ततः ते अभवन् सुवर्गमिति सुभागम् लोकम् आयन् यत् अस्य मध्यन्दिने मध्यरात्र इति मध्यरात्रे व्रतं भवति मध्यतः वै अन्नेन भुञ्जते मध्यतः एव तत् ऊर्जं दत्ते भ्रातृव्याभिभूत्या इति भ्रातृव्या अभिभूत्ये भवति आत्मना अपरेति अस्य भ्रातृव्यः भवति गर्भः वै एषः यत् दीक्षितः योनिः दीक्षितविमितमिति दीक्षितः विमितं यत् यत् दीक्षितः दीक्षितविमितादिति दीक्षिता विमितात् प्रवसेदिति प्रावसेत् यथा योनेः गर्भः स्कन्दति तादृग् एव तत् न प्रवस्तव्यमिति प्रवस्तव्यम् आत्मनः गोपीठाय एषः वै व्याघ्रः कुलगोप इति कुलगोपः यद् अग्निः तस्मात् यद् दीक्षितः प्रवसेदिति। असेत् सायेन ईश्वरानोत्सायेत्यनो उत्साय प्रवस्तव्यमिति प्रावस्तव्यम् आत्मनः गुप्ते दक्षिणतः एतत् वै यजमानस्य आयतनमित्यायतनं स्वे एव आयतन इत्यायतने स्वये अग्निम् अभ्यावृत्येत्यभि आवृत्य देवताः एव यज्ञम् अभ्यावृत्येत्यभि आवृत्य पुरोह विषीति पुरः हविषि देवयजनगिति देवायजने याजयेते कामयेता उपेति येनम् उत्तरयेत्युदरः यज्ञः नमेते अभीति सुवर्गमिति सुवः लोकां जयेते इति एतते वै पुरोह विदिति पुरः हविः देवयजनमिति देव यस्य होता प्रातरनुवाकमिति प्रातः अनुवाकम् अनुब्रुवन्नित्यनो ब्रुवन् अग्निम् अपः आदित्याम् अभीति विपश्यतीति विपश्यति उपेति येनम् उत्तर इत्युदरः यज्ञः नमति अभीति सुवर्गमिति सुवः लोकं जयति आप्ते देवयजन देवयजने याजयेते भ्रातृव्यवन्तमिति भ्रातृव्यावन्तम् पन्थां वा अधिस्पर्शयेदित्यधि स्पर्शयेते कर्तां वा यावत् न अनसे यातवै रथाय आप्तं देवयजनमिति देवयजनम् आप्नोति एव भ्रातृव्यं न एनं भ्रातृव्यः आप्नोति एकोन्नत इत्येक उन्नतेः देवयजन इति देवायजने याजयेते पशुकाममिति पशु कामं एकोन्नतादित्येक उन्नतात् वै देवयजनादिति देवायजनात् अङ्गिरसः पशून् असृजन्त अन्तरा सदो हविर्धाने इति सदः हविर्धाने उन्नतमित्युत् उन्नतं स्यात् एतत् वै एकोन्नतमित्येक उन्नतं देवयजनमिति देवायजनं पशुमानिति पशुमान् एव भवति त्र्युन्नत इति त्रि उन्नते देवयजन इति देवायजने याजयेते स्वर्गकाममिति सुवर्गकामं त्र्युन्नतादिति त्रि उन्नतात् देवयजन देवयजनादिति देवायजनात् अङ्गिरसः सुवर्गमिति सुवहागं लोकम् आयन् अन्तरा आहवनीयमित्याहवनीयं च हविद्धानमिति हविदानं च। भ्रातृव्यः आप्नोति एकोन्नत इत्येकान्नते देवयजन इति देवायजते याजयेते पशुकाममिति पशुकामम् एकोन्नतादित्येका उन्नता देवै देवयजनादिति देवायजनात् अङ्गिरसः पशून् असृजन्त अन्तरा सदा हविर्धाने इति सदः हविर्धाने उन्नतमित्युन्नतं स्यात् एतत् वै एकोन्नतमित्येक उन्नतं देवयजनमिति देवायजनं पशुमानिति पशुमान् एव भवति त्र्युन्नत इति त्रि उन्नते देवयजन इति देवायजने याजयेते सुवर्गकाममिति सुवर्गकामं त्र्युन्नतादिति त्रि उन्नतात् वै देवयजनादिति देवायजनात् अङ्गिरसः सुवर्गमिति सुवहागं लोकम् आयन् अन्तरा आहवनीयमित्या आहवनीयं च हविर्धानमिति हविः धानं च उन्नतमित्युन्नतं स्यात् अन्तरा हविर्धानमिति हविः धानं च सदः अन्तरा सदः च गार्हपत्यमिति गार्हपत्यं च एतत् वै त्र्युन्नतमिति त्रि उन्नतं देवगजनमिति देवागजनं सुवर्गमिति सुवहागं एव लोकं एति प्रतिष्ठित इति प्रतिष्ठिते देवयजन इति देवायजने याजयेते प्रतिष्ठाकाममिति प्रतिष्ठा कामम् एतत् वै प्रतिष्ठितमिति प्रतिष्ठितं देवयजनमिति देवायजनं यते सदृश्यै सत्याहारक्षां निरृत्येति निरृत्या एव अस्या यज्ञं ग्राहयति व्यावृत्त इति वि आवृत्ते देवयजन इति देवायजने याजयेते व्यावृत्काममिति व्यावृते कामम् यं पात्रे वा तल्पे वा मीमागुंसेरन् प्राचीनम् आहवनीयादित्या आहवनीयाते प्रवणमिति प्रावणं स्यात् प्रतीचीनं गार्हपत्यादिति गार्हपत्यात् एतत् वै व्यावृत्तमिति वि आवृत्तम् देवयजनमिति देवायजनं वीति पाप्मना भ्रातृव्येण येति वर्तते न एनम् पात्रेण तल्पे मीमागुं सन्ते कार्ये देवयजन इति देवायजने याजयेते भूतिकाममिति काममिति भूतिकामं कार्या वै पुरुषः भवति एव उन्नतमित्युन्नतं स्यात् अन्तरा धानमिति हविः धानं च सदः च अन्तरा सदा च गार्हपत्यमिति गार्हपत्यं च एतत् वै त्र्युन्नतमिति त्रि उन्नतं देवयजनमिति देवायजनं स्वर्गमिति सुहागम् एव लोकं यदि प्रतिष्ठित इति प्रतिष्ठिते देवयजन इति देवायजने याजयेते प्रतिष्ठाकाममिति प्रतिष्ठा कामम् एतत् वै प्रतिष्ठितमिति प्रतिष्ठितं देवगजनमिति देवायजनं यत् सर्वतः समं प्रतीति एव तिष्ठति यत्र अन्या अन्या अन्याः अन्याः ओषधयः व्यतिशक्ता इति वि अतिशक्ताः स्युः तत् याजयेते पशुकाममिति पशुकामम् एतत् वै पशूनां रूपं रूपेण एव पशून् अवेति रुन्धे पशुमानिति पशुमान् एव भवति निरृति गृहीत इति निरृति गृहीते देवयजन इति देवा गजने याजकेते यं कामयेत निरृत्येति निरृत्या एव अस्याजज्ञं ग्राहयेयम् इति एतत् वै निरृति गृहीतमिति निरृति गृहीतं देवयजनमिति देवा गजनं यते सदृश्यै सत्या आहारक्षां निरृत्येति निरृत्या एव अस्या यज्ञं ग्राहयति व्यावृत्त इति वि आवृत्ते देवयजन इति देवायजने याजयेते व्यावृत्काममिति व्यावृते कामं यं पात्रे वा तल्पे वा मीमागुंसेरन् प्राचीनम् आहवनीयादित्या आहवनीयाते प्रवणमिति प्रावणं स्यात् प्रतीचीनं गार्हपत्यादिति गार्हपत्यात् एतत् वै व्यावृत्तमिति वि आवृत्तम् देवयजनमिति देवायजनं वीति पाप्मना भ्रातृव्येण एति वर्तते न एनं पात्रेण तल्पे। सर्वे मीमागुं सन्ते एकाद्ये गजनिति देवागजने याजयेते भूतिकाममिति भूतिकामं कार्यः वै पुरुषः भवति एवातेभ्यः उत्तरवेदिरित्युत्तरवेदिः जिगुंहीः रूपं कृत्वा उभयान् अन्तरा अपक्रम्येत्यपक्रम्य अधिष्ठते ते देवाः अमन्यन्ता इतरान् वै उपावर्षतीत्युप आवर्षति ते इदं भविष्यन्ति इति ताम् उपेति अमन्त्रयन्ता सा अब्रवीत् वरं वृणैः सर्वान् मया कामान् वीति अश्नवथा पूर्वां तु महा अग्नेः आहुतिरित्याहुतिः अश्नवतैः इति तस्मात् उत्तरवेदिमित्युत्तरवेदिं पूर्वाम् अग्नेः व्याघातयन्तीति आघातयन्ति वारे व्रतमिति वारे व्रतम् हि अस्यै संयया परीति मिमीते मात्रा एव अस्यै सा अथो इति युक्तेन एव युक्ताम् अवेति रुन्धेः वित्तायनीति वित्तायनी मे असि इति आह वित्ता हि एनान् आवते दिक्तायनीति दिक्तायनी मे असि इति आह दिक्तान् हि एनान् आवते अवतात् माहानाथितम् इति आह नाथितान् हि एनान् आवते अवतात् महाव्यथिताम् इति आह व्यथितान् हि एनान् आवते विदेः अग्निः नभः नाम अग्नेः अङ्गिरः इति त्रिः हरति ये एव एषु लोकेषु अग्नयः तान् एव अवेति रुन्धेः तूष्णीं चतुर्थं हरति अनिरुक्तमित्यनिः उक्तम् एव अवेति रुन्धेः जगुंहीः असि महिषीः असि इति आह जगुंहीः एषा रूपं कृत्वा उभयान् अन्तरा अपक्रम्येत्यपक्रम्य अतिष्ठते उरो प्रथस्व उरो ते यज्ञपतिरिति यज्ञपतिः प्रथतामिति आह यजमानम् एव प्रजयेति प्रजया पशुभिरिति पशुभिः प्रगति ध्रुवा असि इति समिति हन्ति धृत्यै देवेभ्यः सन्धस्वा देवेभ्यः कुम्भस्व इति अवेति च उक्षति प्रेति च गिरति शुद्ध्यै इन्द्रघोष इति इन्द्रघोषः स्वाहा पशुभिरिति पशुभिः पुरस्तात् पातु इति आह दिग्भ्य इति दिग्भ्यः एव येनान् प्रेति उक्षति देवान् च इति उत्तरवेदिरित्युत्तरवेदिः उपाववर्तीत्युप आववर्ति इह एव वीति जयामहै इति असुराः वज्रम् उद्यत्येत्युतो यत्या देवान् अभीति आयन्ता तान् इन्द्रघोष इति इन्द्रघोषः वसुभिरिति वसुभिः पुरस्तात् अपेति अनुदता मनोजवागति मनः जवाः पितृभिरिति पितृभिः दक्षिणतः प्रचेता इति प्रचेताः रुद्रैः पश्चात् विश्वकर्मेति विश्वकर्मा आदित्यैः उत्तरत इत्युत्तरतः यत् एवम् उत्तरवेदिमित्युत्तरवेदिं प्रोक्षतीति प्रवक्षति दिग्भ्य इति दिग्भ्यः एव तत् यजमानः मातृजाने प्रेति नुदते इन्द्रायतेन शालावृकेभ्यः प्रेति अयच्छते दक्षिणतः उत्तरवेद्या इत्युत्तरवेद्याः आदन्यते प्रोक्षणीनामिति प्राउक्षणीनाम् उच्छिष्येते च्युते शिष्येता तदे दक्षिणतः उत्तरवेद्या इत्युत्तरवेद्यै नीति नयेते यत् एव क्रूरां तते तेन समिगति यां दिश्यात् तां ध्यायेत् शुचा एव एनम् अर्पयति सा उत्तरवेदिरित्युत्तरवेदिः अब्रवीत् सर्वान् मया कामान् वीति अश्नवथा इति ते देवाः कामयन्ता असुरान् भ्रातृजान् अभीति भवेम इति सा अजहवोः जगं ब्रह्मेः असि। सपत्नसाहीति साहीति सपत्न साही स्वाहा इति ते असुरान् भ्रातृयान् अभीति अभवन् ते असुरान् भ्रातृयान् अभिभूयेत्यभिभूय अकामयन्त प्रजामिति प्राजां विन्देमहि इति ते अजोभोसगं हे असि सुप्रजावनिरिति सुप्रजा स्वाहा इति ते प्रजामिति प्राजा अविन्दन्त ते प्रजामिति प्राजा वित्त्वा अकामयन्त पशून् विन्देमहि इति ते अजोभोसगं हे असि रायस्पोषवनिरिति स्वाहा इति ते पशून् अविन्दन्त ते पशून् वित्त्वा अकामयन्त प्रतिष्ठामिति प्रतिष्ठाम् विन्देमहि इति ते अजोभोसगं हे असि आदित्यवनिरित्यादित्य वनि स्वाहा इति ते इमां प्रतिष्ठामिति प्रतिष्ठाम् अविन्दन्त ते इमां प्रतिष्ठामिति प्रतिष्ठां वित्त्वा अकामयन्त देवताः उपेति यामा इति ते अजोभोसगं हे असि येति वः देवान् देवयत इति देवायते यजमानाय स्वाहा इति ते देवताः उपेति आयन्ने पञ्च कृत्वा व्याघारयति दिवि आघारयति पञ्चाक्षरेति पञ्चाक्षराः पङ्क्ति पाङ्गः यज्ञाय एव अवेति रुन्धेः अक्षया आघारयति दिवि आघारयति तस्मात् अक्षया असवाङ्गानि प्रेति हरन्ति प्रतिष्ठित्या इति प्रतिसिद्धिः भूतेभ्यः स्वाहा इति सृजम् उदिति गृह्णाति ये एव देवाः भूताः तेषां तते भागधेयमिति भागाधेयं तान् एव तेन प्रीणाति पौतुद्रवान् परिधीनिति परिधीन् परिधि दधाति येषां लोकानां विधृत्या इति विधृत्यै अग्नेः त्रयः जाजागुंसः प्रातरः आसन्ने ते देवेभ्यः हव्यं वहन्तः प्रीति अमीयन्त सः अग्निः अभिभेदे इत्थं पावस्यः आर्तिं यदि हरिष्यति इति सः निलायता सहायां वनस्पतिषु अवसत् तां पौतुद्रौ ताम् ओषधीषु तां सुगन्धिते जन इति सुगन्धि ते जने यां पशुषु तां वेत्वस्यान्तरा शृङ्गे इति तां देवताः प्रैषमिति ऐच्छन्ने ताम् अन्विति अविन्दन्ने ताम् अब्रुवन्ने संज्ञानं विज्ञानं प्रज्ञानं जानदभिजानते सङ्कल्पमानं प्रकल्पमानमुपकल्पमानमुपकल्प्तं क्लुप्तं तेयोपसीयायत्सम्भूतं भूतं चित्रकेतुप्रभानाभान् सम्भान् ज्योतिष्मागस्तेजस्वानारभग्निस्तवन्नभितवन्ने रोचनो रोचमानः कल्याणाः। జౌవనమురాయలకు పెట్టని కోట. అతివ జౌవనమురాయలకు పెట్టని కోట పతిమదన సుఖరాజ్య భారంబు నిలుప, పతిమదన సుఖరాజ్య భారంబు నిలుప. అతివ జౌవనమురాయలకు పెట్టని కోట పతిమదన సుఖరాజ్య భారంబు నిలుప, పతిమదన సుఖరాజ్య భారంబు నిలుప. కాంత కనుచూపు మేఘంబులోపలి మెరుగు కాంతుని మనంబు చీకటి పాపను, కాంత కనుచూపు మేఘంబులోపలి మెరుగు కాంతుని మనంబు చీకటి పాపను. ఇంటి చక్కని వదన మిందు బింబము విభుని వంత కనుదోయి కలువల చొక్క జేయ, ఇంటి చక్కని వదన మిందు బింబము విభుని వంత కనుదోయి కలువల చొక్క జేయ. అతివ జౌవనమురాయలకు పెట్టని కోట పతిమదన సుఖరాజ్య భారంబు నిలుప, పతిమదన సుఖరాజ్య భారంబు నిలుప. అలివేణి ధమ్మిల్ల మంధకారపు భూమి కలికి రమణునకునే కథమొసగను, అలివేణి ధమ్మిల్ల మంధకారపు భూమి కలికి రమణునకునే కథమొసగను. పొలచికి బాహువులు పువ్వు నీగెల కొనలు పొలసి ప్రాణేశువల పొలల తలబెనచ, పొలతికి బాహువులు పువ్వు నీగెల కొనలు పొలసి ప్రాణేశువల పొలల తలబెనచ. అతివ జౌవనమురాయలకు పెట్టని కోట పతిమదన సుఖరాజ్య భారంబు నిలుప, పతిమదన సుఖరాజ్య భారంబు నిలుప. పంకజానన రూపు బంగారులో నిక్కు వెంకటేశ్వరు సిరులు వెదజల్లగా, పంకజానన రూపు బంగారులో నిక్కు వెంకటేశ్వరు సిరులు వెదజల్లగా. చిన్న